नमः सर्वेभ्यः। भाषापाकः द्वितीयः इत्यस्य अद्य षोडशः पाठः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। पूर्वस्मिन् वर्गे तद्धितप्रकरणस्य अध्ययनं समाप्तम्। अद्य अग्रे सरामः। निजन्तप्रकरणम् इति अग्रिमः विषयः। णिच इति द्वादशेभ्यः सनादिप्रत्ययेभ्यः अन्यतमः प्रत्ययः। णिच् इति विकरणप्रत्ययः नास्ति, सनादिप्रत्ययेषु अस्य परिगणनं भवति। अस्य प्रयोगेण नित्यम् आतिदेशिकधातोः निर्माणं भवति। सनाद्यन्ता धातवः इति सूत्रम्। कुत्र कुत्र णिच् प्रत्ययः भवति इति चेत् चुरादिगणस्य धातुभ्यः स्वार्थे इत्युक्ते धातोः यः अर्थः धातुपाठे निर्दिष्टः अस्ति तस्मिन् एव अर्थे णिच् प्रत्ययः भवति। अन्यगणस्य धातुभ्यः अपि कुत्रचित् स्वार्थे णिच् प्रत्ययः भवति। अस्माभिः धातुपाठस्य अध्ययनसमये अयं बिन्दुः पूर्वमपि दृष्टः। कुत्रचित् केषाञ्चन धातूनां विषये स्वार्थे अपि णिच् प्रत्ययः प्रयुक्तः दृश्यते। देवदत्तः हस्तिनम् आरोहयति इत्यत्र स्वार्थे णिच् प्रत्ययः अस्ति। सर्वेभ्यः अपि धातुभ्यः इत्युक्ते चुरादिगणस्य धातुभ्यः अन्येभ्यः अपि धातुभ्यः प्रेरणार्थे तु णिच् प्रत्ययः अवश्यं भवति। पिता पुत्रेण पत्रं लेखयति, देवदत्तः चोरयति इति उदाहरणानि। एतत् सर्वं तु धातुभ्यः णिच् प्रत्ययः कथं भवति इत्यस्मिन् विषये। किञ्च प्रातिपदिकेभ्यः अपि णिच् प्रत्ययः भवति। सर्वेभ्यः प्रातिपदिकेभ्यः तत् करोति तदा चष्टे, आचष्टे इत्युक्ते वदति, तत् करोति तदा चष्टे इति गणसूत्रेण णिच् प्रत्ययः भवति। सत्यं वदति, सत्यापयति, श्लोकेन उपस्तौति, वदति इत्यस्यैव अर्थः श्लोकयति, अश्वेन अतिक्रमति, अश्वयति इति तत्र भिन्नानि उदाहरणानि। एतादृशे णिच् प्रत्यये परे पूर्वमपि अस्माभिः दृष्टं प्रातिपदिकात् धात्वर्थे बहुलमिष्टवच्च इति सूत्रेण इष्ठन् इति शब्दसदृशी प्रक्रिया भवति। तद्धितप्रकरणस्य अध्ययनसमये अयं विषयः अस्माभिः दृष्टः। सर्वे अपि निजन्तः धातवः यत्र णिच् प्रत्ययः प्रयुज्यते तत्र सिद्धः धातुः नित्यं ह्रस्व इकारान्तः एव अस्ति। णिच् प्रत्यये णकारचकारयोः इत्संज्ञा लोपः भवति, इकारः अवशिष्यते। अतः पठ प्लस णिच् पाठी, कथ प्लस णिच् कथी, दा प्लस णिच् दापि, तत्र सर्वत्र अन्तिमः धातुः इकारान्तः एव अस्ति। इति सर्वम् अत्र मया पीठिकारूपेण उपस्थापितम्। इदानीम् अस्माकं पुस्तके विद्यमानानां णिजन्तप्रत्ययस्य लेखानाम् अध्ययनं प्रारभामहे। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 94-शततमः पाठः संक्षेपेण णिजन्तप्रक्रियायाः विषये तथा च मित्वस्य विषये किञ्चित् प्रतिपादयति। तत्र आदौ धातुपाठे विद्यमानानां धातूनां गणद्वयं कृतमस्ति। हलन्ताः धातवः, अजन्ताः च धातवः। एतेषां विषये णिजन्तप्रक्रियायां केचन भेदाः विशेषाः दृश्यन्ते। तत्र अजन्तधातुषु 90+ धातवः अदन्ताः सन्ति। इत्युक्ते एतेषाम् अन्ते ह्रस्व अकारः विद्यते। इत्संज्ञक अकारः न, अपि तु ह्रस्व अकारः। धातुपाठं पश्यामश्चेत् तत्र फिल्टर् इत्यत्र अन्तिमः वर्णः अत्र अस्ति, अन्त्यवर्णः। तत्र अदन्तः इत्युक्ते अकारान्तः कः धातुः, मार्ग, कथ, वर, गण एते सर्वेपि दशमगणीयाः धातवः। एतेषां सर्वेषाम् अन्ते अराउंड 97 entries are there.
एतेषां सर्वेषाम् अन्ते ह्रस्व अकारः अस्ति, अतः 90 प्लस धातवः अन्ते ह्रस्व अकारः विद्यते। एते अदन्ताः धातवः, एते सर्वे चुरादिगणे स्थापिताः सन्ति। एतेषां णिजन्त प्रक्रियायाम् अतो लोपः इति सूत्रेण अन्तिम अकारस्य लोपः भवति। अतः कथ इति धातुः स्वीक्रियते चेत् अकारस्य लोपः भवति, अन्यत् किमपि कार्यं न भवति, अकारस्य लोपः भवति। कथ प्लस ई कथी इति तत्र आतिदेशिकधातुः अग्रे कथयति इति रूपम्। अनेन प्रकारेण ह्रस्व अकारान्तानां धातूनां विषये अकारलोपे कृते रूपं सिद्ध्यति। आकारान्त धातूनां विषये पुगागमे कृते पुक् इत्युक्ते प इति आगमः तत्र भवति, तेन रूपं सिद्ध्यति। दा इत्यस्य दापयति, धा इत्यस्य धापयति। अनेन प्रकारेण आकारान्त धातूनां पुगागमे कृते रूपं सिद्ध्यति। ई वर्णान्त इत्युक्ते ह्रस्वः इकारः दीर्घः ईकारः, उवर्णान्तः ह्रस्वः उकारः दीर्घः उकारः, रुवर्णान्तः ह्रस्वः उकारः दीर्घः ऋकारः। एतादृशानां धातूनां विषये अचोणिति इति सूत्रेण वृद्धिं कृत्वा रूपं सिद्ध्यति। नी इत्यस्य नै इति परिवर्तनं कृत्वा नाययति, भू इत्यस्य भौ इति परिवर्तनं कृत्वा भावयति, कृ इत्यस्य कार् इति परिवर्तनं कृत्वा कारयति इति अत्र प्रक्रिया सिद्ध्यति। अन्ये धातवः, so we are running in the sequence a ई उ रु रु and then a I o औ। लकारान्तः धातवः न सन्ति, अतः a I o औ। एकारान्त ओकारान्त ऐकारान्त औकारान्त धातूनां विषये आदौ तत्र आकारादेशः भवति। So in all the cases, in the first step you get an akaradesha. So gai, for example, will become ga, or say dhyai will become dhya, glai will become gla, and then आकारान्त धातूनां विषये यथा पुगागमः भवति तथैव अत्रापि पुगागमः भवति। अतः आदौ आकारादेशः, तदनन्तरं पुगागमः, ग्लापयति, दापयति इत्येतानि रूपाणि सिद्ध्यन्ति। अनेन प्रकारेण अजन्त धातूनां विषये धातोः अन्तिमं स्वरं दृष्ट्वा तत्र विशिष्टा प्रक्रिया विद्यते। हलन्त धातूनां विषये हलन्त धातुषु उपधावर्णस्य चिन्तनं करणीयम्। येषु धातुषु उपधायाम् अकारः विद्यते तत्र अत उपधायाः इत्यनेन वृद्धिः इत्युक्ते आकारः भवति। पठ पाठयति, लड लाडयति इति उदाहरणानि। उपधायां यत्र आकारः मूलरूपेण अस्ति तत्र किमपि न भवति। उपधायां यत्र ह्रस्वः इकारः, ह्रस्वः उकारः, नो चेत् ह्रस्वः ऋकारः विद्यते तत्र तस्य गुणः भवति। लिख becomes लेखयति, चुर becomes चोरयति, कृश becomes कर्षयति। अनेन प्रकारेण अजन्त धातुषु अन्तिमं वर्णं दृष्ट्वा हलन्त धातुषु उपधावर्णं दृष्ट्वा तत्र प्रक्रियायां केचन विशेषाः प्रवर्तन्ते। तत्र हलन्त धातुषु कश्चन विशेषः अपि अस्माभिः ज्ञेयः। केचन हलन्त धातवः मित्तः स्वीक्रियन्ते। इत्युक्ते एते सर्वे धातवः मित् संज्ञकाः सन्ति। एतेषु इत्संज्ञकरूपेण मकारः विद्यते इति स्वीक्रियते। वस्तुतः तु धातौ इत्संज्ञकरूपेण मकारः नास्ति, परन्तु केचन हलन्त धातवः by definition we call them as mitta. So if you go to the dhatu patha, see the filter on the left hand side, anubandha or itsamnya, you can see mitta is a entry over here. If you select that, you will see all the mitta dhatus being listed over here. We are going to talk about these mitta dhatus in details in this particular lesson. परन्तु ये हलन्त धातवः मित्तः सन्ति तेषां विषये अत उपधायाः इति सूत्रेण आकारादेशः इत्युक्ते वृद्ध्यादेशः यदा क्रियते तदा तदनन्तरं पुनः ह्रस्वादेशः भवति। सो अत उपधायाः इत्यनेन उपधावृद्धौ कृतायां मितां ह्रस्वः इति भिन्नेन सूत्रेण तत्र उपधा ह्रस्वः भवति। सो घट्ट उपधायाम् अकारः अस्ति, सो अत उपधायाः will convert it to घाटी
and then mitam hraswah will bring it back to ghati. So ghata ityasya ghati ghatayati iti bhavati. Vyatha ityasya adau vyathi तदनन्तरं व्यथि व्यथयति इति भवति. अतः हलन्तधातुषु किं स्मर्तव्यं? सामान्यनियमौ तु द्वौ. उपधायाम् अकारः अस्ति चेत् तस्य वृद्धिः, उपधायां ह्रस्व इकारः उकारः ऋकारः अस्ति चेत् तस्य गुणः. तत्र तृतीयः विशेषनियमः, ये धातवः मितः सन्ति तेषां विषये अतोपधायाः इत्यनेन वृद्धि आदेशे कृते तदनन्तरम् उपधावर्णस्य ह्रस्वादेशः अपि भवति. तदनन्तरमेव अन्तिमं रूपं सिद्ध्यति. एते सर्वे तु सामान्यनियमाः. केषाञ्चन अजन्त हलन्त धातूनां विषये कानिचन विशिष्टानि कार्याणि प्रवर्तन्ते. कुत्रचित् जुक इति आगमः भवति, कुत्रचित् नुक इति आगमः भवति. भिन्नानि विशेषसूत्राणि तत्र सन्ति. एतेषाम् अध्ययनम् अत्र नापेक्षते, परन्तु केवलं सामान्यरूपेण अजन्त धातुषु किं भवति, सामान्यरूपेण हलन्त धातुषु किं भवति इत्येव अत्र ज्ञेयम्. एतान् नियमान् विहाय अन्येषां धातूनां विषये किमपि परिवर्तनं न भवति. क्षम्प इत्यस्य क्षम्पयति इति भवति, तर्क इत्यस्य तर्कयति इति भवति. इति सर्वम् उक्त्वा तदनन्तरम् अस्मिन् एव लेखे मित् इत्यस्मिन् विषये किञ्चित् विस्तरेण प्रतिपादितम् अस्ति. अतः मितः धातवः इत्युक्ते किम्? तत्र मित्त्वं कथं लभ्यते, कथं सिद्ध्यति इति सर्वम् इदानीं किञ्चित् विस्तरेण पश्यामः. धातुपाठे वस्तुतः कस्मिन् अपि धातौ म इति इत्संज्ञकः वर्णः नास्ति, तथापि धातुपाठे कानिचन गणसूत्राणि विद्यन्ते. Understand this statement once again. सूत्रपाठे यानि सूत्राणि विद्यन्ते तानि भिन्नानि. धातुपाठे वस्तुतस्तु धातवः सन्ति, परन्तु एतेषु धातुषु एव embedded within them are certain Ganasutras. These Ganasutras give some specific additional properties for the dhatus. There are around some 30-35 Ganasutras across the entire Dhatupatha. Tatra Jalapute api filters ityatra miscellaneous iti section madhye Ganasutrani. This option is there. If you select this option, you will apply the filter Ganasutrani. Tatra Dhatupathe vidyamanani sarvani api Ganasutrani क्रमेण द्रष्टुं शक्यन्ते. एतैः भिन्नैः गणसूत्रैः केचन धातवः मित्त्वं स्वीकुर्वन्ति. Not all Ganasutras are about the mittva. Different Ganasutras have different purpose. Some of them are about the mittva. So for example, something that immediately stands out is this second one, घटादयः मित्तः. So घटादयः धातवः इत्युक्ते घट इत्यस्मात् आरभ्य अग्रे विद्यमानाः धातवः सर्वे मित्तः भवेयुः. So all these dhatus should be technically called as mitta dhatus is the meaning of this Ganasutra. So घटादयः मितः इति तत्र प्रमुखं गणसूत्रम्. अनेन सूत्रेण बहवः धातवः मित्संज्ञकाः भवन्ति. Around 60 dhatus get the mittva because of this. एतेषां सर्वेषां ण्यन्त प्रक्रियायां मितां ह्रस्वः इत्यनेन उपधारस्वः भवति. सो घट आदौ तु अतोपधायः इत्यनेन घाटी इति अवश्यं भवेत्, because that's an independent sutra. This is not an utsarga apavada going on. Two different sutras acting at two different points in the prakriya. So आदौ तु उपधा दीर्घः अवश्यं भवति. तदनन्तरं मितां ह्रस्वा इत्यनेन ह्रस्वादेशे कृते घटयति इति रूपं भवति. कुत्रचित् अतोपधायाः इत्यनेन दीर्घादेशे न कृते अपि ह्रस्वादेशः प्रवर्तते. So अतोपधायाः, as I mentioned, is an independent sutra. It might or might not do the vruddhi, but if the dhatu belongs to Ghatadi Gana, you will have a chance to apply mitam hrasvah and make a hrasvadesh over there. So shra ityasya dhatoh pugagame krute shrapi तदनन्तरं तस्य ह्रस्वे मितां ह्रस्वः इत्यनेन ह्रस्वे कृते श्रपयति इति सिद्ध्यति. अनेन प्रकारेण, so this is the most important गणसूत्रं घटादयः मितः. घटादिगणे विद्यमानानां धातूनाम् अनेन गणसूत्रेण मित्त्वं विधीयते. मित्त्वस्य फलं किम् इति चेत्
णिजन्त प्रक्रियायां धातोः उपधायां विद्यमानस्य आकारस्य ह्रस्वादेशः अकारः भवति इति अत्र अस्य आशयः। इदानीं केचन धातवः केवलं विशिष्टे अर्थे एव घटादिगणे स्वीक्रियन्ते। धातूनाम् अनेकार्थाः सन्ति इति पूर्वम् अस्माभिः दृष्टं। तत्र केचन धातवः सर्वेषु अर्थेषु घटादिगणे न सन्ति, अपि तु विशिष्टेषु अर्थेषु एव घटादिगणे तेषां प्रयोगः क्रियते। अतः तत्र कस्मिन् अर्थे धातुः प्रयुक्तः अस्ति इति दृष्ट्वा तत्र मितां ह्रस्वः इति सूत्रं प्रयोक्तव्यम् उत न प्रयोक्तव्यं तस्य निर्णयः करणीयः। यथा ज्ञा इति धातुः अस्ति, मारण टू किल, तोषण टू प्लीज, निशामन टू सी, एतेषु भिन्नेषु अर्थेषु अस्य धातोः प्रयोगः भवति। एतेषु अर्थेषु अयं धातुः घटादिगणे स्वीक्रियते, अतः एतेषु अर्थेषु उपधारस्वं कृत्वा ज्ञपयति इति रूपं भवति। परन्तु अन्यस्मिन् अर्थे यथा अवबोधने इत्यस्मिन् अर्थे अयं धातुः घटादिगणे न स्वीक्रियते, अतः अस्मिन् अर्थे तस्य ण्यन्तं रूपं ज्ञापयति इति भवति। अनेन प्रकारेण घटादयः मितः इति मुख्यं सूत्रं, तत्र केचन धातवः विशिष्टे अर्थे घटादिगणे स्वीक्रियन्ते। तत्र अन्यानि अपि कानिचन सूत्राणि तत्र गणसूत्रेषु मित्वार्थं पाठितानि सन्ति। यथा अत्र जनि जृष क्नसु रञ्जो मन्ताश्च इति द्वितीयं गणसूत्रम् इम्मीडियेट्लि आफ्टर् घटादयः मितः। अनेन गणसूत्रेण किमुच्यते? धातुपाठे विद्यमानेन जनि जृष क्नसु रञ्जो मन्ताश्च इति गणसूत्रेण केचन अन्ये धातवः मितः स्वीक्रियन्ते। जन धातु, जृष धातु, क्नस धातु, रञ्ज धातु, एते सर्वे धातवः मितः स्वीक्रियन्ते। अतः एतेषां सर्वेषां धातूनां विषये तथा च अमन्ताश्च येषाम् अन्ते अम इति विद्यते तेषां विषये यथा क्रम, गम, रम, नम इत्येतेषां सर्वेषां विषये मितां ह्रस्वः इत्यनेन णिजन्तप्रक्रियायाम् उपधारस्वः भवति। जनयति, जरयति, गमयति, रमयति इति भिन्नानि उदाहरणानि। अतः अत्र प्रामुख्येन सूत्रद्वयं घटादयः मितः तथा च जनिजृष्क्नसु रञ्जो मन्ताश्च। इदानीम् अत्र अपि एतेषां गणसूत्राणाम् अपवादस्वरूपेण अन्यानि गणसूत्राणि पाठितानि सन्ति। कः अर्थः? जनिजृष्क्नसु रञ्जो मन्ताश्च इति सूत्रेण किमुच्यते? अमन्ताः धातवः येषाम् अन्ते अम इति विद्यते, नम गम इत्यादयः, एतादृशाः धातवः मितः ज्ञेयाः इति सामान्यः नियमः। परन्तु तत्र केषाञ्चन अमन्तधातूनां विषये निषेधः अपि पाठितः अस्ति। So 3 sutras are there. न कमि अमि चमाम. So simple sutram, negation has been told. Shamo darshane, niyama has been told. Only in a specific meaning this dhatu is to be considered mita. Yamaha apariveshane, niyama has been told. In specific artha this dhatu has to be considered mita. अतः न कम्यमि चमाम इति गणसूत्रेण कम अम चम एतेषां धातूनां मित्वं निषिध्यते। सो यद्यपि एते सर्वे अमन्ताः सन्ति, अतः एतेषां विषये जनिजृष् इति सूत्रेण तत्र मित्वं भवितुमर्हति, तथापि अनेन निषेधसूत्रेण तद् मित्वं निषिध्यते। अतः कामयति, आमयति, आचामयति इति रूपाणि भवन्ति। अनेनैव प्रकारेण शमो दर्शने इति धातोः विषये दर्शने इति अर्थे मित्वं निषिध्यते। सो न कम्स एज एन अनुवृत्ति। शमो दर्शने इति धातोः विषये अत्र मित्वं निषिध्यते। अतः तस्मिन् अर्थे इत्युक्ते दर्शनम् अस्मिन् अर्थे शामयति इति रूपं भवति, अन्येषु अर्थेषु शमयति इति रूपं भवति। अनेनैव प्रकारेण यम इति धातोः अपरिवेशणे इत्यस्मिन् अर्थे
मित्वं निषिध्यते यमो अपरिवेशणे इति गणसूत्रं नकारः तत्र अनुवृत्तिरूपेण आगच्छति अतः यम धातोः अपरिवेशणे इत्यस्मिन् अर्थे मित्वं निषिध्यते अन्येषु अर्थेषु परिवेशणम् इत्यस्मिन् अर्थे मित्वम् अवश्यं भवति यत्र यत्र मित्वम् अस्ति तत्र उपधारस्वः अतः यमयति इति रूपम् यत्र यत्र मित्वं नास्ति तत्र उपधा वृद्धिः इत्युक्ते आकारः अतः यामयति इति रूपम् अनेन प्रकारेण अस्मिन् पाठे आदौ अजन्त धातूनां विषये हलन्त धातूनां च विषये सामान्य रूपेण नुजन्त प्रक्रियायां किं भवति तदुक्त्वा अनन्तरं मित् इति संज्ञा केषां धातूनां विषये भवति तथा च मिद्भ्यः धातुभ्यः केन सूत्रेण उपधारस्वः भवति तथा च तस्मिन् सन्दर्भे विद्यमानानि कानिचन गणसूत्राणि तत्रापि विद्यमानानि निषेधस्वरूपकाणि नियमस्वरूपकाणि वा गणसूत्राणि सर्वाणि अपि अस्मिन् पाठे चर्चितानि सन्ति किञ्च एतत् सर्वम् उक्त्वा अन्ते एकस्य विशिष्टस्य धातोः विषये वाक्यद्वयं तत्र उक्तं दृश्यते क्वथ इति धातुः भ्वादिगणस्य क्वथ इति धातुः अस्ति टु बॉइल टु कुक इति अर्थः अयं धातुः मित् अस्ति उत नास्ति इत्यस्मिन् विषये मतद्वयं वर्तते so there is a difference of opinions amongst the grammarians तत्र माधवीय धातु वृत्तौ अयं धातुः घटादिगणे स्वीकृतः अस्ति अतः तत्र घटादयः मितः इत्यनेन मित्वं वर्तते अतः तस्य णिचि उपधारस्वे कृते क्वथयति इति रूपं भवति अन्ये बहवः वैयाकरणाः अमुं धातुं घटादिगणे नैव स्वीकुर्वन्ति so there is a difference of opinion तेषां मतेन अस्य णिचि उपधारस्वः न भवति येन अत उपधायाः इति दीर्घे कृते क्वाथयति इति रूपं सिद्ध्यति अनेन प्रकारेण अस्मिन् पाठे आदौ मित्वस्य चिन्तनं कृत्वा तदनन्तरम् अन्ते क्वथ इति धातोः विषये किञ्चित् मित्वस्य विषये मतभेदः विद्यते इति स्पष्टीकृतमस्ति अत्रैव भवतां पुस्तके विद्यमानस्य 94-तमस्य पाठस्य अध्ययनं समाप्तम् भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 49-अधिकशततमः पाठः अस्मिन् पाठे णिच् प्रत्ययान्ताः धातवः वाक्ये कथं प्रयुज्यन्ते इत्यस्मिन् विषये चर्चा कृता अस्ति वेरी इंटरेस्टिंग टॉपिक लेट्स सी तत्र धातोः णिच् प्रत्ययस्य योजनेन यः आतिदेशिक धातुः सिद्ध्यति तस्य स्वस्य भिन्नः कर्ता वर्तते अतः तत्र द्विकर्तृकत्वं संभवति not to be confused with द्विकर्मकत्वं द्विकर्तृकत्वं कीदृशं द्विकर्तृकत्वं so if you take a sentence लेखयति इति धातुः तत्र स्वीक्रियते तर्हि मूलरूपेण लेखनक्रियायाः कर्ता कश्चन अन्यः so the son पुत्रः इति लेखनं करोति अतः लेखनक्रियायाः कर्ता पुत्रः परन्तु लेखनक्रियां प्रेरयति तादृशः कर्ता तु पिता अतः मूलधातुः लिख तस्य कर्ता पुत्रः अयं कर्ता शुद्धकर्ता प्रयोज्यकर्ता इति नाम्ना ज्ञायते this word must be understood properly this is not shuddha versus ashuddha kind of thing shuddha ityukte it is not tinged with णिच् so it is free of णिच् pratyaya so we call it shuddha so शुद्धकर्ता और प्रयोज्यकर्ता नाम्ना ज्ञायते आतिदेशिक धातुः लेखी इति तस्य कर्ता पिता this is called प्रयोजककर्ता और हेतुकर्ता so these terms come in pair शुद्धकर्ता वर्सेस हेतुकर्ता और प्रयोज्यकर्ता वर्सेस प्रयोजककर्ता अनेन प्रकारेण अत्र द्विकर्तृकत्वं संभवति इदानीं यदा वाक्यस्य लेखनं क्रियते तदा किं कुर्मः कीदृशी विभक्तिः तत्र प्रयुज्यते इति चेत्
निजंत धातूनां कर्तरि प्रयोगे प्रयोजक कर्तृपदम प्रथमा विभक्त्या निर्दिश्यते. So this प्रयोजक कर्ता, पिता for example, you use a prathama on it. प्रयोज्य कर्तृपदम सामान्य रूपेण तृतीयया निर्दिश्यते. सो पुत्र इति शुद्ध कर्ता अस्ति, नो चेत् प्रयोज्य कर्ता अस्ति, तस्य तृतीया विभक्तिः भवति. कर्तृकरणयोस्तृतीया इति सूत्रं. किम् उदाहरणं? पुत्रः पत्रं लिखति इति शुद्धवाक्यम्. अस्य वाक्यस्य कर्ता पुत्रः. इन्द्रनिजन्त प्रयोग पिता पुत्रेण पत्रं लेखयति इत्यत्र तस्य तृतीया विभक्तिः भवति. अनेन प्रकारेण अत्र अस्मिन् वाक्ये, दिस पॉइंट इज वेरी इंपॉर्टेंट, अस्मिन् वाक्ये कति कर्तारः सन्ति? हाउ मेनी कर्तास् आर देयर? टू कर्तास् आर देयर. One is the prayojaka karta, which is in prathama. Second is the prayojya karta, which is in tritiya. There are two kartas, there is one karma and there is one kriya padam. Therefore we say there is a dvikartrukatvam. This is a normal rule. Parantu केषाञ्चन धातूनां विषये किं भवति इति चेत् प्रयोज्यकर्ता स्वस्य कर्तृसंज्ञां त्यक्त्वा कर्मसंज्ञां स्वीकरोति. This प्रयोज्यकर्ता, obviously not in this example but in other examples, this प्रयोज्यकर्ता forgets that it is karta and it assumes a new role of being a karma. Understand this point. This prayojya karta cannot simultaneously be karta and karma both. Either it has to remain the karta or it has to leave the property of being a karta and then assume the property of being a karma. So keshanchana dhatunam vishaye prayojya karta swasya kartru samnyam tyaktva karma samnyam svikaroti. As soon as it becomes a karma, you will use a dvitiya vibhakti, karmani dvitiya iti sutram. अतः पुत्रः शेते इति शुद्धं वाक्यम्. अस्य निजन्त प्रयोगे माता पुत्रं शाययति. So पुत्र is the शुद्ध कर्ता. शयन क्रियायाः कर्ता पुत्रः. अत्र निजन्त प्रयोगे अनेन कर्त्रा, अनेन कर्तृपदेन कर्तृसंज्ञां त्यक्त्वा कर्मसंज्ञा स्वीकृता. अतः माता पुत्रं शाययति इति परिवर्तनं भवति. शयनक्रियायाः कर्ता निजन्त प्रयोगे कर्मपदरूपेण स्वीक्रियते. अतः तस्य द्वितीयायां प्रयोगः भवति. अतः अत्र ऑब्वियस क्वेश्चन, केषाञ्चन धातूनां विषये कर्ता रिमेन्स कर्ता, whereas केषाञ्चन धातूनां विषये कर्ता becomes कर्म. सो पश्यामः. तत्र शुद्ध धातोः कर्तृपदस्य ण्यन्ते कर्मत्वं कुत्र कुत्र भवति इति चेत् गतिबुद्धि प्रत्यवसानार्थ शब्द कर्मा कर्मकाणाम् अणिकर्ता सणौ इति सूत्रेण येषां धातूनां निर्देशः कृतः अस्ति तेषां विषये शुद्ध धातोः कर्ता ण्यन्त प्रयोगे कर्मत्वं प्राप्नोति. Simple sutram, actually it just lists the meaning. Gati, buddhi, so gatyarthakaha dhatavaha, buddhyarthaka. Let's see one by one. Gatyarthakaha dhatavaha. So putraha vidyalayam gacchati iti shuddham vakyam. Pita putram vidyalayam gamayati. Tatra शुद्धकर्ता पुत्रः. अत्र धातुः गत्यर्थकः अस्ति. अतः ण्यन्त प्रयोगे पुत्रः इत्यनेन कर्तृपदं त्यक्त्वा कर्म संज्ञा स्वीकृता. अतः तस्य द्वितीया विभक्तिः भवति. पिता पुत्रं विद्यालयं गमयति. सो दैट इज गति. बुद्धि, बुद्ध्यर्थकाः धातवः related to learning, knowledge, understanding and so on, intellectual exercises. शिष्यः व्याकरणं पठति, गुरुः शिष्यं व्याकरणं पाठयति. प्रत्यवसान means to eat, भोजनार्थकाः धातवः. शिशुः क्षीरं पिबति, माता शिशुं क्षीरं पाययति. सो शिशुम् इति तत्र द्वितीया कर्मत्वं स्वीकृतम्.
गति बुद्धि प्रत्यवसानार्थ शब्द कर्म। शब्द कर्म इत्युक्ते तादृशाः धातवः येषां कर्मपदं शब्दं। शब्दम् इत्युक्ते वाक्यं, गीतं, सम काइंड ऑफ साउंड इति वर्तते। अतः शब्दकर्मकाः धातवः। शिष्यः गीतं गायति, गुरुः शिष्यं गीतं गापयति। Again it has entered in the dvitiya. And ante shabda karma and akarmaka. So the last category is akarmaka. अकर्मकाः धातवः तेषां विषये अपि यथा शिशुः शेते इत्यत्र माता शिशुं शाययति। शिशु इति शब्दः मूलरूपेण कर्ता आसीत्, कर्तृपदं त्यक्त्वा इदानीं कर्मसंज्ञा स्वीकृता। अतः गतिबुद्धिप्रत्यवसानार्थ इति सूत्रे येषां धातूनाम् अर्थानां वा संकलनं कृतमस्ति तेषां विषये शुद्धधातोः कर्ता ण्यन्त प्रयोगे कर्मत्वं प्राप्नोति। Now it is not just this sutram, the immediate next sutram is also in the same category. So gati buddhi pratyavasanarth shabda karma karmakana manikarta sano rukroranyatarasyam. ru iti dhatuः तथा कृ इति धातुः करोति, कृ इति धातुः एतयोः विषये अन्यतरस्यां विकल्पेन कर्मत्वं भवति। So the shuddha karta can either remain karta or it can become karma. It cannot do both things. It has to choose one. So either it will remain as a karta in the nijanta prayoga or it will become karma in the nijanta prayoga. Ataha ru iti dhatuः तत्र भृत्यः घटं हरति इति सामान्यः शुद्धः प्रयोगः। तत्र निजन्त प्रयोगः क्रियते चेत् स्वामी भृत्यं घटं हारयति और स्वामी भृत्येन घटं हारयति। भृत्येन इति कदा? यदा मूलधातोः कर्ता निजन्त प्रयोगे अपि कर्तृसंज्ञकं भवति तत्र स्वामी भृत्येन घटं हारयति इति प्रयोगः। परन्तु यत्र मूलधातोः कर्ता निजन्त प्रयोगे कर्मत्वं स्वीकरोति तत्र स्वामी भृत्यं घटं हारयति इति प्रयोगः। अनेनैव प्रकारेण कृ धातोः विषये अपि देवदत्तः कटं करोति इति शुद्धं वाक्यं, स्वामी देवदत्तं कटं कारयति, नो चेत् स्वामी देवदत्तेन कटं कारयति इति अत्र प्रामुख्येन सूत्रद्वयम्। अत्र कानिचन वार्तिकानि अपि सन्ति। गतिबुद्धि प्रत्यवसानार्थ इत्यस्मिन् एव सूत्रे पंच वार्तिकानि षड् वार्तिकानि वा तत्र स्थापितानि वर्तन्ते। Your book has only listed these vartikas without really talking anything in details, so I'll just quickly go through these. Most of these vartikas are negations. So ni vayyoho na, so ni dhatu वह धातु they are gatyarthaka परंतु तेषां विषये न भवति इत्युक्ते कर्तु शुद्ध कर्तुः कर्म संज्ञा न भवति। अधिखाद्योः न, भक्षेः अहिंसार्थस्य न, शब्दायतेः न, अनेन प्रकारेण केषाञ्चन धातूनां विषये तत्र गतिबुद्धिसूत्रस्य निषेधः उक्तः अस्ति। अन्येन केनचित् वार्तिकेन तत्र नूतनानां धातूनां विषये एतत् विधानं कृतमस्ति जल्पति प्रभृतीनाम् उपसंख्यानम्। सो जल्पति भाषते इत्येतेषां धातूनां विषये तथा च दृश इति धातोः विषये, दृशेश्च इति वार्तिकं, दृश इति धातोः विषये यद्यपि एतेषां धातूनां परिगणनं गतिवृद्धि प्रत्यवसानार्थ इत्यत्र न भवति तथापि शुद्धकर्ता अत्र अवश्यं कर्मत्वं प्राप्नोति इति अत्र आशयः। अतः पिता पुत्रं धर्मं जल्पयति, भाषयति, दर्शयति इति अत्र उदाहरणानि संगच्छन्ते। अतः अत्र मुख्यरूपेण सूत्रद्वयं कानिचन वार्तिकानि सन्ति। एतेषु सर्वेषु स्थलेषु यत्किमपि न उक्तम् अस्ति तत्र तत्र सर्वत्र कर्तृपदस्य कर्तृसंज्ञा एव भवति, कर्मसंज्ञा न भवति। अतः पूर्वम् उक्तयोः सूत्रयोः अत्र निर्दिष्टेषु वार्तिकेषु वा येषां धातूनां निर्देशः न विद्यते तेषां विषये शुद्धधातोः कर्तृपदस्य ण्यन्ते कर्मसंज्ञा न भवति, तत्र कर्तृसंज्ञा एव वर्तते।
वर्तते। अनेन प्रकारेण एतेषां सर्वेषां नियमानां किञ्चित् तत्र निर्देशः चिन्तनं पुस्तके कृतमस्ति। तदनन्तरं संक्षेपेण तत्र पुस्तके एव 9 उदाहरणानि उक्तानि सन्ति. So because there are these 9 examples given in your book, obviously these specific examples are extremely important for your exam. So we will go through them. So he has categorized them into 9 groups. It's basically combination of the sutras that we and vartikas that we studied right now. He has combined all those groups, removed some complex vartikas and just made some 9 groups. So gatyarthakaha dhatavaha पिता बालकं विद्यालयं गमयति, बुद्ध्यर्थकाः अध्यापकः छात्रं श्लोकं बोधयति, प्रत्यवसानार्थकाः माता शिशुम् अन्नं भोजयति, भोजनार्थकाः, शब्दकर्मकाः धातवः अध्यापकः बालं वेदम् अध्यापयति, अकर्मकाः धातवः तरुणः वृद्धम् उपवेशयति, जल्पति प्रभृतीनां गुरुः शिष्यं पद्यार्थं जल्पयति, दृश इति धातुः पिता शिशुं शुकं दर्शयति, रू इति धातुः स्वामी भृत्यं घटं हारयति, कृ इति धातुः स्वामी देवदत्तं कटं कारयति. So we already seen all these categories using those sutras and vartikas is just listed in a sequential manner. These examples are specifically very important for your exam. अनेन प्रकारेण अत्र अस्मिन् पाठे णिजन्त प्रयोगस्य वाक्यं कथं करणीयं, तत्र शुद्ध धातोः यः कर्ता तस्य णिजन्त प्रयोगे कर्तृसंज्ञा एव कुत्र भवति, नो चेत् कर्तृसंज्ञां त्यक्त्वा कर्मसंज्ञा कुत्र भवति इत्यस्मिन् विषये विस्तरेण प्रतिपादितम् अस्ति. अत्रैव भवतां पुस्तके विद्यमानस्य 49-अधिक-100तमस्य पाठस्य अध्ययनं समाप्तम्. भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 50-अधिक-100तमः पाठः ण्यन्तस्य धातोः कर्मणि प्रयोगे कथं वाक्यं सिद्ध्यति इत्यस्मिन् विषये विस्तरेण नियमान् प्रतिपादयति. तत्र पूर्वस्मिन् लेखे पूर्वस्मिन् पाठे ण्यन्तः धातुः कर्तरि प्रयोगे कथं प्रयुज्यते, तत्र शुद्धकर्तुः कर्तृसंज्ञा कुत्र भवति, शुद्धकर्तुः कर्मसंज्ञा कुत्र भवति इत्यस्मिन् विषये अस्माभिः विस्तरेण चर्चा कृता. इदानीं तस्य काउंटर पार्ट तादृशानि वाक्यानि कर्मणि प्रयोगे लेखितुम् इच्छामश्चेत् कीदृशं परिवर्तनं करणीयं, कुत्र प्रथमा भवति, कुत्र द्वितीया भवति, कुत्र तृतीया भवति, अन्यापि काचित् विभक्तिः सम्भवति चेत् कुत्र भवति इति सर्वस्य चिन्तनम् अत्र अस्मिन् लेखे कृतमस्ति. तत्र णिजन्त धातुयुक्तं यद् वाक्यं, यथा पिता पुत्रेण पत्रं लेखयति एतादृशं णिजन्त धातुयुक्तं यद् वाक्यं तस्य कर्मणि परिवर्तनं कर्तुम् आहत्य तिस्रः पद्धतयः सन्ति. There are 3 methods by which you, or 3 choices by which you can convert a nijanta sentence into karmani form. All dhatus cannot have all these methods. Some dhatus can only take one method, some dhatus can take 2 methods, like that. So kasya dhatoः विषये कस्याः पद्धतेः प्रयोगः करणीयः इत्यस्मिन् विषये नियमाः सन्ति. तत्र आदौ मया एताः तिस्रः पद्धतयः संक्षेपरूपेण उच्यन्ते. तदनन्तरं का पद्धतिः कस्य धातोः विषये इत्यस्मिन् सन्दर्भे चिन्तनं कुर्मः. So this is a table. You will not find this in your book. I just created it for ease of explanation. तत्र तिस्रः पद्धतयः सन्ति. 3 rows are there. I will walk you through this table slowly. Don't directly jump on it. अत्र किम् अस्ति इति चेत् एकं णिजन्तं वाक्यं स्वीकुर्मः. पिता पुत्रेण पत्रं लेखयति. तस्मिन् वाक्ये किम् अस्ति?
there is a hetu karta or prayojak karta. There is a shuddha karta which might have become karma or might not have become karma, and there is original karma, the patra or the grantha, whatever. So there are these three components that we have to focus, we have to pay attention. Shuddha karta, tasya karmani prayoge ka vibhakti, कर्म पदम तस्य कर्मणि प्रयोगे का विभक्ति, हेतु कर्ता इत्युक्ते प्रयोजक कर्ता तस्य कर्मणि प्रयोगे का विभक्ति. So let's start with a simple one. This prayojak karta always goes in tritiya. यत्र यत्र निजन्त वाक्यस्य कर्मणि परिवर्तनं क्रियते तत्र तत्र प्रयोजक कर्तृपदस्य नित्यं तृतीया विभक्तिः भवति. So across all these methods you see tritiya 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 over here. In the examples also, pita has become pitra, pita has become pitra, and pita has become pitra. This is the pradhana karta, the main karta of your nijanta action. It always goes in the tritiya. The complexity starts when we deal with the shuddha karta. We already have enough complexity. The shuddha karta might have become karma or might have stayed karta. Tatra kashana kleshaha klishtata tatra vartate pashyamah. So shuddha karta might go in the prathama, it might go in the dvitiya, or it might go in the tritiya, and that's where the paddhati has been numbered. So prathama paddhati ityukte shuddha karta goes in prathama, dvitiya paddhati ityukte shuddha karta goes in dvitiya, and tritiya paddhati means shuddha karta goes in tritiya. So the complexity is at the level of the shuddha karta. It might go in prathama, it might go in dvitiya, and it might go in tritiya. Understand this. In the original sentence, it was either in tritiya or in dvitiya. If the shuddha karta was also the nijanta karta, then it was in tritiya. If the shuddha karta was the karma in the nijanta prakriya, then it was in dvitiya. So the initial state is either tritiya or dvitiya. When you convert it to karmani, it will become either prathama or dvitiya or tritiya. These are the three methods. Karma padasya vishaye kim bhavati? So karma pada, because it is karma, in the karmani prayoga, it has a tendency of going to prathama. Karma padam nityam prathamayam bhavati. So karma pada has a tendency to go in prathama. So as much as possible, it will go in prathama. But if shuddha karta is in prathama, then the karma pada does not go over there. It will remain in dvitiya. So tatra dvitiya paddhatihi, tritiya paddhatihi. In these two paddhatis, the karma pada can happily go in prathama. But in the first paddhati, because the shuddha karta has already occupied that place, karma pada prefers to remain in dvitiya. This is basically a way to remember this table. So hetu kartrupadamasti tasya nityam tritiya bhavati. Shuddha kartrupadamasti tasya prathama vibhaktihi, dvitiya vibhaktihi, no chet tritiya vibhaktihi. And karma padam yadasti tasya kim bhavati? Shuddha kartuhu prathama asti chet tasya dvitiya, no chet tasya prathama. So shuddha kartuhu prathama asti chet tasya dvitiya, shuddha kartuhu dvitiya asti chet tasya prathama. So this gets exchanged. You can say that in method 1 and method 2, one of the shuddha karta and karma is in prathama, other is in dvitiya. And in the third method, the karma padam remains in the prathama. So udaharanam, let's see one example and then we will go to the list of dhatus. So essentially, after you understand this table, all that we need to learn is keshanchana dhatunam vishaye prathama paddhatihi, keshanchana dhatunam vishaye dvitiya paddhatihi, keshanchana dhatunam vishaye tritiya paddhatihi. That's all that we need to understand. So please spend a few minutes and understand this table in details. तत्र एकमेकम् उदाहरणं पश्यामः. पिता पुत्रं ग्रामं गमयति इति तत्र सामान्यं वाक्यम्. अस्य वाक्यस्य विषये तत्र प्रथमा पद्धति प्रयुज्यते. So putram, which is the shuddha karta, it is now going to go in prathama. So we have putraha. Then the karma padam, which is gramam, it is going to remain in dvitiya. So we have gramam, and the hetu karta, it will go in tritiya. So we have pitra. So pitra putraha gramam gamyate. Anena prakareణ अत्र प्रथमा पद्धति प्रयुज्यते.
The example of the second method is pita putram shlokam bodhayati. Atra putra iti shuddha karta. It goes or remains in dvitiya. So putra remains as putra. The karma padam finds the scope in prathama and immediately jumps over prathama. So shlokam becomes shlokaha. Pita converts to pitra. So pitra putram shlokaha bodhyate. In the third method, the example is pita putrena grantham lekhayati. Tatra pita becomes pitra, that's the hetu karta. The shuddha karta also goes in tritiya. So putrena remains as putrena, and the karma padam, it finds a scope and jumps onto prathama. So grantham becomes granthaha. So pitra putrena granthaha lekhyate. अनेन प्रकारेण निजन्त धातु युक्तस्य वाक्यस्य कर्मणि परिवर्तनं कर्तुं तत्र तिस्रः पद्धतयः सन्ति. इदानीं प्रत्येकं पद्धतिं स्वीकृत्य इयं पद्धतिः केषां धातूनां विषये प्रयुज्यते इति पश्यामः. So it is extremely important for you to understand these three methods in proper details, and then the next thing will be very clear or very simple over here. Let us take a step back and understand what we studied regarding the Kartari Prayoga, so it will become even more easy. Kartari Prayoge अस्माभिः किं दृष्टं? शुद्ध धातोः यः कर्ता तस्यैव अभिधानं प्रयोज्यकर्ता और शुद्धकर्ता सामान्य रूपेण तस्य तृतीया विभक्तिः कर्तरि प्रयोगे पिता पुत्रेण पत्रं लेखयति. परन्तु तत्र सूत्रद्वयं विद्यते. कानिचन वार्तिकानि सन्ति. गतिबुद्धि प्रत्यवसान रुक्रोरन्यतरस्यां जलपदि प्रभृतीनां दृशेश्च एंड सो ऑन. एतेषां विषये किं भवति? शुद्धकर्तुः कर्मसंज्ञा भवति. अतः कर्तरि प्रयोगे तस्य द्वितीया विभक्तिः भवति पिता पुत्रं विद्यालयं गमयति इति. इदानीं because in this kartari part itself we have two sections. In one section the karta remains in tritiya, in second section the karta goes in dvitiya. Let's tackle the karmani part also using these two sections. So tatra prarambhe yatra shuddha karta kartru rupena iva tishtati. The shuddha karta does not become the karma. Essentially none of these sutras are applicable. So shuddha karta remains the karta. यत्र शुद्ध कर्तुः ण्यन्त प्रयोगे कर्म संज्ञा न भवति तत्र निजन्त वाक्यस्य कर्मणि परिवर्तनार्थं तृतीया पद्धतिः स्वीक्रियते. तृतीया पद्धति means what? You don't have to go back to the table. The number of the paddhati is the vibhakti of the shuddha karta. So tritiya paddhati means the shuddha karta goes in tritiya, therefore karma goes in prathama, there and the prayojaka karta is always in the tritiya. So just by looking the number of the paddhati, the table should appear in front of your eyes. You do not need to go back to the table. So tatra nijanta vakyasya karmani parivartanartham tritiya paddhatiः भवति. अतः शुद्ध कर्तुः तृतीया, प्रयोजक कर्तुः तृतीया, कर्मपदस्य प्रथमा. केषु वाक्येषु? यत्र गति बुद्धि and so on is not applicable, यत्र शुद्ध कर्ता ण्यन्त प्रयोगे अपि कर्तृ संज्ञकः अस्ति तत्र. यथा पिता पुत्रेण ग्रंथम लेखयति. So there is a tritiya over here. So पित्रा पुत्रेण ग्रंथः लेख्यते. स्वामी भृत्येन घटं हारयति. स्वामिना भृत्येन घटः हार्यते. राजा सेवकेन फलानि नाययति. राज्ञा सेवकेन फलानि नायन्ते. सर्वत्र यत्र यत्र मूलवाक्ये शुद्धकर्ता कर्तृसंज्ञकः अस्ति तत्र तत्र कर्मणि प्रयोगे तृतीया पद्धतिः इत्युक्ते शुद्धकर्तुः तृतीया विभक्तिः, कर्मपदस्य प्रथमा विभक्तिः, प्रयोजककर्तुः तु नित्यं तृतीया विभक्तिः. So we solved half of the case. Let's go to the second half where गतिबुद्धि प्रत्यवसानार्थ नोचेत रुक्रोरन्यतरस्यां नोचेत केनचित् वार्तिकेन कर्तृपदस्य इत्युक्ते शुद्ध कर्तृपदस्य कर्म संज्ञा निजन्त प्रयोगे कृता अस्ति. सो तत्र किम् अस्ति? यत्र शुद्ध कर्तुः ण्यन्त प्रयोगे कर्म संज्ञा भवति तत्र
What was the sutram? Gati buddhi pratyavasanartha and so on. So what were the categories? We had gatyarthaka dhatus, we had buddhyarthaka dhatus, we had bhaksharthaka dhatus. So gati, buddhi, pratyavasana, shabda karma, akarmaka, and other dhatus. We had rukroranyatarasyam, or we had other vartikas and so on. Let's combine all of them together. So I would like to make these 6 categories. शुद्ध कर्तुः ण्यन्त प्रयोगे यत्र कर्म संज्ञा भवति तत्र one of these 6 categories we apply, and here is where the most complexity appears. So please pay attention. These middle 3 categories, बुद्ध्यर्थकाः धातवः, भक्षार्थकाः धातवः, and शब्दकर्मकाः धातवः. So these middle 3 categories, for these categories you can either use the prathama paddhati or you can use the dvitiya paddhati based on your choice. So nijechaya swasya ichham anusrutya, according to your wish, you can either use the prathama paddhati or dvitiya paddhati. For whom? For this middle 3. So let's take one example. Anyani udaharanani agre vakshante. Let's take one example. Pita putram grantham bodhayati. Understand, in the original sentence the original karta, shuddha karta, has gone into dvitiya because we are dealing with that section. Where shuddha karta was in the tritiya, that section is finished. Now we are dealing with the case where the shuddha karta is in the dvitiya. So tatra buddhyarthakah ayam dhatuh bodhayati iti dhatuh asti. Tatra, if you use the prathama paddhati, shuddha karta will go in the prathama, so karma will go in the dvitiya. So putraha and grantham. Once again, if you use the prathama paddhati, the shuddha karma, the name of the paddhati is the vibhakti in which the shuddha karta goes. So if you use the prathama paddhati, the shuddha karta goes in the prathama. The karma does not get a scope to go in the prathama, so it remains in the dvitiya. The nyanta karta is always in the tritiya. There is no confusion over there. So pitra putraha grantham gamyate bodhyate. Pitra putraha grantham bodhyate. Typing mistake over here. Or the reverse. Dvitiya paddhatihi prayujyate chet shuddha karta will go in dvitiya. Therefore the karma will go in prathama. The prayojaka karta is always in the tritiya. So pitra putram dvitiya paddhati granthaha bodhyate. So बुद्ध्यर्थकः धातुः अस्ति, भक्ष्यार्थकः धातुः अस्ति, शब्दकर्मकः धातुः अस्ति, तर्हि प्रथमा पद्धतिः अपि भवितुं शक्यते, प्रथमा पद्धत्याः अपि उपयोगः भवितुम् अर्हति, द्वितीयायाः पद्धत्याः अपि उपयोगः भवितुम् अर्हति. It is completely up to you. What about the remaining cases? So gatyarthakaha is pending, akarmaka is pending, and avashishta, drusha, and so on, kru and so on are all pending. So etesham sarvesham vishaye prathama paddhatihi eva bhavet. So for the remaining 3 cases there will always be prathama paddhati, which means that the shuddha karta will go in the prathama and therefore the karma will remain in the dvitiya. So पिता पुत्रं ग्रामं गमयति इत्यत्र पुत्र इति शुद्धकर्ता, तस्य प्रथमा विभक्तिः पुत्रः, ग्राम इति कर्म तस्य द्वितीया एव ग्रामं, पिता पित्रा, so निजन्त कर्ता will always go in तृतीया, पित्रा पुत्रः ग्रामं गम्यते. अनेनैव प्रकारेण अकर्मक धातूनां विषये नो चेत् दृश जल्प इत्यादीनां विषये प्रथमा पद्धति एव. पिता शिशुं शुकं दर्शयति, तत्र शिशु इति शुद्धकर्ता, तस्य प्रथमा विभक्तिः पित्रा शिशुः शुकं दर्शते इति रूपं सिद्ध्यति. अनेन प्रकारेण कर्तरि प्रयोगे यत्र शुद्धकर्ता तृतीयया निर्दिश्यते तेषु स्थलेषु कर्मणि प्रयोगे तृतीया पद्धतिः इत्युक्ते शुद्धकर्ता पुनः तृतीयया एव. परन्तु यत्र गतिबुद्धि इत्यनेन अन्येन वा केनचित् सूत्रेण शुद्धकर्तुः कर्म संज्ञा भवति, तत्र कर्मणि प्रयोगे
बुद्ध्यर्थकानां भक्ष्यार्थकानां शब्दकर्मकानां विषये प्रथमा पद्धतिः उत द्वितीया पद्धतिः, अन्येषां विषये प्रथमा पद्धतिः इति अत्र निर्णयः, इति अत्र नियमः। इदानीं this prathama paddhati, dvitiya paddhati and so on is my own terminology. I just created it for this presentation. It's not a standard one. So you cannot go to your paper and write I am using prathama paddhati and dvitiya paddhati. They'll give you 0 marks. So idanim vyakyaneshu asmin sandarbhe kim uktam asti tat pashyamah. So now that the concept is clear, let's actually see how the vyakyanas talk about it. Asmin sandarbhe siddhanta kaumudyam kimuchyate. This verse, this phrase has to be memorized. बुद्धिभक्षार्थयोः शब्दकर्मकाणां निजेच्छया. The same thing I was teaching earlier, but now you have to memorize this shloka. बुद्धिभक्षार्थयोः शब्दकर्मकाणां निजेच्छया. So let's go to the previous screen. बुद्धिभक्षार्थयोः तथा च शब्दकर्मकाणां निजेच्छया is what he says. बुद्धिभक्षार्थयोः शब्दकर्मकाणां निजेच्छया प्रयोज्य कर्मणि. In all other cases the prayojya karma gets a prathama. So prayojya karmani anyesham. So prathama iti tatra adhyaharah. Prayojya karmani anyesham. So anyesham prayojya karmani prathama buddhi bhaksharthayoho shabda karmakanam cha nijechaya. So this shloka is only about this slide. Yatra shuddha kartuhu nyanta prayoge karma samnya bhavati. तत्र एतादृशं डिविजन विभागः एतादृशा कथं कृतः अस्ति इति तत्र तेन श्लोकेन तया कारिकया निर्दिश्यते. बुद्धिभक्षार्थयोः शब्दकर्मकाणां निजेच्छया प्रयोज्य कर्मणि अन्येषां ण्यन्तानां लादयो मताः. लादयो मताः इत्युक्ते लकारादीनां कृदन्तानां तिङन्तानां च यत्र प्रयोगः क्रियते णिजन्तानां विषये तत्र कर्मणि कथं परिवर्तनं करणीयम् अस्य एते अयं नियमः कारिकारूपेण उपस्थापितः अस्ति. So what is the meaning of this karika? शुद्ध कर्तुः ण्यन्ते यत्र कर्मसंज्ञा भवति. The second slide. शुद्ध कर्तुः ण्यन्ते यत्र कर्मसंज्ञा भवति तत्र बुद्ध्यर्थकानां प्रत्यवसानार्थकानाम् इत्युक्ते भक्षार्थकानां शब्दकर्मकाणां धातूनां विषये कस्यापि एकस्य कर्मपदस्य प्रथमा भवति. Understand this point. Let's go to the table once again. When you have the Shuddha Karta going into the karma, you actually have two karmas. You have the Shuddha Karta becoming the karma, and you have the karma pada which is originally karma. So you have two karmas. One of them becomes prathama. So either this will become prathama and this remains dvitiya, or this will become dvitiya and this will go into prathama. So one of them is prathama. That is exactly the way this Kaumudi has written it, or that is exactly the way the Siddhanta has been explained. Yatra shuddha kartuhu nyante karma samnya bhavati tatra karma dvayam मूल कर्म पदम एकम शुद्ध कर्तुः कर्म संज्ञा भवति तद अपरम तद गौण कर्म तत्र बुद्ध्यर्थकानां प्रत्यवसानार्थकानां शब्दकर्मकाणां धातूनां विषये कस्यापि एकस्य कर्मपदस्य प्रथमा भवति. सो दैट्स द निजेच्छा विवक्षा अपरस्य द्वितीया भवति. अन्येषां विषये द गत्यर्थ एंड द अवशिष्टस एंड द अकर्मकास अन्येषां विषये प्रयोज्य कर्मणः शुद्ध धातोः यः कर्ता यः इदानीं कर्मपदं प्राप्तवान् कर्मसंज्ञां प्राप्तवान् तस्य एव प्रथमा भवति. सो दैट्स द प्रथमा पद्धतिः इन आवर लैंग्वेज. प्रधानकर्मणः तु द्वितीया एव. यत्र शुद्ध कर्तुः ण्यन्ते कर्मसंज्ञा न भवति. So that's the first slide. When the Shuddha Karta is also in the Tritiya, तत्र शुद्ध कर्तुः तृतीया विभक्ति कर्मपदस्य प्रथमा विभक्ति कर्मणि प्रयोगे. And the simplest case is the प्रयोजक कर्ता. It is always in the तृतीया. प्रयोजक कर्तुः सर्वत्रैव तृतीया विभक्तिः पित्रा पुत्रेण लेखः लिख्यते. So पित्रा is in the तृतीया. So again अस्मिन् पाठे अपि इमां कारिकाम् उक्त्वा बुद्धिभक्षार्थयोः शब्दकर्मकाणां निजेच्छया प्रयोज्य कर्मण्यन्येषां ण्यन्तानां लादयो मतः इमां कारिकाम् उक्त्वा भवतां पुस्तके कानिचन उदाहरणानि दत्तानि सन्ति.
So again, these specific examples are very important from the point of view of exam. So let's go through these examples one by one. So initially, now we are going to not go in a different groups, but we are going to go in a sequence, and at every point you have to remember which category does it belong to. So gatyarthakah asti chet prathama paddhati, which means the shuddha karta goes in the prathama. So pita balakam vidyalayam gamayati, pitra balakaha vidyalayam gamyate. Buddhyarthaka, the next example is buddhyarthaka. Remember, buddhyarthaka means you have a choice. Tatra निजेच्छया किमपि कर्तुं शक्यते. सो अध्यापकः छात्रं श्लोकं बोधयति, तत्र अध्यापकेन, that part remains in tritiya, but you can say छात्रः श्लोकं बोध्यते और छात्रं श्लोकः बोध्यते, either is okay. The next is pratyavasanaartha, again you have a choice. So माता शिशुम् ओदनं भोजयति, मात्रा शिशुः ओदनं भोज्यते और मात्रा शिशुम् ओदनः भोज्यते. The next is Shabda Karmaka. Again, you have a choice. Either Prathama Paddhatihi or Dvitiya Paddhatihi. So, Adhyapakaha Balam Vedam Adhyapayati. Tasya kim bhavati? Adhyapakena Balaha Vedam Adhyapyate. Adhyapakena Balam Vedaha Adhyapyate. It's just sort of flipped. In one case, one will be Prathama. In other case, other will be Prathama. In all other cases, we have covered the important Buddhi, Bhaksha and Shabda Karma. We have covered Buddhi, Bhaksha and Shabda Karma. So in all other cases, you don't have a choice. Prathama Paddhatihi. Ityukte Shuddha Karatuhu Tatra Prathama Vibhaktihi Bhavati. Ataha Tarunaha Vruddham Upaveshayati. Tarunena Vruddhaha Upaveshyati. Guru Shishyam Padyartham Jalpayati. Guruna Shishyaha Padyartham Jalpyati. पिता शिशुं शुकं दर्शयति, पित्रा शिशुः शुकं दर्श्यते. स्वामी भृत्यं घटं हारयति, स्वामिना भृत्यः घटं हार्यते. Bhrityah goes into Prathama. Remember, for Ru Dhatu and Kru Dhatu, there is a different complexity. In case of Ru and Kru, this Bhritya can optionally be Bhrityena. If it is Bhrityena, we have to resort to Tritiya Paddhati. So Swami Bhrityena Ghatam Harayati. That is similar to Pita Putrena Lekham Lekhayati. So Swami Bhrityena Ghatam Harayati ityatra Swamina Bhrityena. So Tatra Tritiya Paddhati eva. But when the Bhritya word optionally takes the Karma Samya, Tatra Karmani Prayoge Tasya Prathama Paddhati Atah Prathama Vibhakti. Swamina Bhrityaha Ghatam Haryate. Similarly for Kru Dhatu, Swami Devadattam Katam Karyati. Tatra Swamina Devadattaha Katam Karyate. No check, if Devadattam itself is in the form of Devadattena, then it remains as Devadattena. Swamina Devadattena Kataha Karyate. Anena Prakareణ अस्मिन् लेखे ण्यन्तधातुभिः निर्मितानि वाक्यानि तेषां कर्मणि प्रयोगः कथं भवति इत्यस्य नियमाः बहूनि उदाहरणानि विस्तरेण चर्चितानि वर्तन्ते. अत्रैव भवतां पुस्तके विद्यमानस्य 50-अधिकशततमस्य पाठस्य अध्ययनं समाप्तम्.